अन्नपूर्ण सुंदरी सौंदर लहरी पद वरक पड़ता महागणपति नमः गुरुभ्यो नमः मा सरस्वत्ये नमः शिवः शक्त्यायुक्तो यदि भवति शक्तः प्रभवितुम् न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतस्त्वाम् आराध्याम् हरिगडविरिञ्चादिभिरपि प्रणन्तुम् स्तोतुम् कथमकृत पुण्यः प्रभवति तनियां संपांसं तव चरण पंकेरुगभवं विरचिहि संजन्वन् विरचयति लोकान विकलं महत्येनं चौरिहि कथमपि सहस्रेण चिरसां हरः संज्योद्यहिनं भजति वसितो दोलन विधिं भवेद्यानाम् अन्तस्तिमिरमिगिर द्वीपनगरी जडानां चैतन्यस्तबकमकरन्द श्रुतिझरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलदौ निमग्नानां दंष्ट्रमुररिपुवराहस्य भवती